श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृद्धिमत् यदा त्वयं मन्त्रकृद्वो भगवानखिलेश्वरः पौरवेन्द्रपुरं हित्वा प्रविवेशात्मसात्कृतम्। परीक्षिदुवाच कुत्र क्षत्तुर्भगवता मैत्रेयेण ससङ्गमः कदा वा सह संवाद एतद्वर्णय नः प्रभो न ह्यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसि प्रश्नः साधुवादोपबृंहितः। सूत उवाच स एव ऋषिवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित्प्रीतात्मा श्रूयतामिति। श्रीशुक उवाच यदा तु राजा स्वसुतान् साधून् पुष्णन्न धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्ठस्य सुतान् विबन्धून् प्रवेश्य लाक्षाभवने ददाह यदा सभायां कुरु देवदेव्याः केशाभिमर्शं सुतकर्मगर्ह्यं न वारयामास नृपस्नुषाया अस्रैर्हरन्त्याः कुचकुङ्कुमानि द्यूते त्वधर्मेण जितस्य साधोः सत्यावलम्बस्य वनागतस्य न याचितोदात्समयेन दायन्तमोजुषाणो यदजातशत्रोः यदा तु पार्थप्रहितः सभायां जगद्गुरुर्यानि जगादकृष्णः न तानि पुंसाममृतायनानि राजानुमेने हतपुण्यलेशः यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन थाहतं मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रोः प्रतियच्छदायन्ति तिक्षतो दुर्विषहन्तवागः सहानुजो यत्र वृकोदरो हि स्वशत्रुः यन्त्वमलं बिभेषि यदा तु पार्थान् भगवान् मुकुन्दो गृहीतवान् स क्षितिदेवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिता शेषनृदेवदेवः स एष दोषः पुरुषद्विडास्ते गृहं प्रविष्टो यमपत्यमत्या पुष्णासि कृष्णाद्विमुखो गतः श्रीस्त्यजाश्वथैनं कुलकौशलाय इत्यूचिवांस्तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण असत्कृतः सत्स्पृहणीयशीलः क्षत्ता सकर्णानुजसौबलेन कयेन मत्रोपजुहावजिह्मन् दास्याः सुतं यद्बलिनैव पुष्टः तस्मिन् प्रतीपः परकृत्यास्ते निर्वास्यतामाशु पुराच्छ्वसानः स इत्थमत्युल्बणकर्णबाणैर्भ्रातुः पुरो मर्मसुताडितोऽपि स्मयन् धनुर्द्वारि निधाय मायां गतव्यथो यादुरुमानयानः स निर्गतः कौरवपुण्यलब्धगजाह्वयात्तीर्थपदः पदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्यामधिष्ठितो यानि सहस्रमूर्तिः वनेषु पुण्योपवनाद्रिकुञ्जेष्वपङ्कतो येषु सरित्सरस्सु अनन्तलिङ्गैः समलङ्कृतेषु चचारतीर्थायतनेष्वनन्यः गां पर्यटन्मेध्यविविक्तवृत्तिः सदा प्लुतोऽधश्शयनावधूतः अलक्षितः स्वैरवधूतकेशो व्रतानि चेरे हरितोषणानि इत्थं व्रजन् भारतमेव वर्षं कालेन यावद्गतवान् प्रभासं तावच्छशासक्षितिमेकचक्रामेकातपत्रामजितेन पार्थः तत्राथ शुश्रावसुहृद्विनष्टिं वनं यथा वेणुजं वह्निनाश्रयम् संस्पर्धया दग्धमथानुशोचन् सरस्वतीं प्रत्यगियाय तूष्णीम् तस्यान्त्रितस्योशनसोमनोश्च पृथोरथाग्नेरसितस्य वायोः तीर्थं सुदासस्य गवाङ्गुहस्य यच्छ्राद्धदेवस्य स आशिषेवे अन्यानि चेह द्विजदेवदेवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्कमुख्याङ्कितमन्दिराणि यद्दर्शनात् कृष्णमनुस्मरन्ति ततस्त्वतिव्रज्य सुराष्ट्रमृद्धं सौवीरमत्स्यान् कुरुजाङ्गलांश्च
कालेन तावद्यमुनामुपेत्य तत्रोद्धवं भागवतं ददर्श। स वासुदेवानुचरं प्रशान्तं बृहस्पतेः प्राप्तनयं प्रतीतम् आलिङ्ग्यगाढं प्रणयेन भद्रं स्वानामपृच्छद्भगवत्प्रजानाम् कच्चित्पुराणो पुरुषौ स्वनाभ्यपद्मानुवृत्त्येह कलावतीर्णौ आसातौर्व्याः कुशलं विधाय कृतक्षणौ कुशलं शूरगेः कच्चित्कुरूणां परमः सुहृन्नो भामः सास्ते सुखमङ्गशौरिः यो वै स्वश्रूणां पितृवद्ददाति वरान् वदान्यो वरतर्पणेन कच्चिद्वरूथाधिपतिर्यदूनां प्रद्युम्नास्ते सुखमङ्गवीरः यं रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिसर्गे कच्चित्सुखं सात्वतवृष्णिभोजदाशार्हकाणामधिपः सास्ते यमभ्यषिञ्चच्छतपत्रनेत्रो नृपासनाधिं परिहृत्य दूरात् कच्चिद्धरे सौम्यसुतः सदृक्ष आस्ते ग्रणीरथिनां साधुसाम्बः असूतयञ्जाम्बवती व्रताढ्या देवं गुहं व्योऽम्बिकया धृतोऽग्रे क्षेमं स कच्चिद्युयुधानास्ते यः फल्गुनाल्लब्धधनुरहस्यः लेभे जसाधोक्षजसेवयैव गतिं तदीयां यतिभिर्दुरापाम् कच्चिद्बुधः स्वस्त्यनमीव आस्ते श्वफल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपां सुष्वचेष्टतप्रेमविभिन्नधैर्यः कच्चिच्छिवं देवकभोजपुत्र्या विष्णुप्रजाया इव देवमातुः या वै स्वगर्भेण बभारदेवं त्रयी यथा यज्ञवितानमर्थम् अपि स्विदास्ते भगवान् सुखं वा यः सात्वतां कामदुघो निरुद्धः यमामनन्ति स्म हि शब्दयोनिं मनोमयं सत्त्वतुरीयमर्थम् अपि स्विदन्ये च निजात्मदैवमनन्यवृत्त्या समनुव्रता ये हार्दिक्यसत्यात्मजचारुदेष्णगदादयः स्वस्ति चरन्ति सौम्य अपि स्वदोर्भ्यां विजयाच्युताभ्यां धर्मेण धर्मः परिपाति सेतुम् दुर्योधनोतप्यत यत्सभायां साम्राज्यलक्ष्म्या विजयानुवृत्त्या किं वा कृताघेष्वघमत्यमर्षि भीमो हि वद्दीर्घतमं व्यमुञ्चत् यस्याङ्घ्रिपातं रणभूर्णसेः मार्गं गदायाश्चरतो विचित्रम् कच्चिद्यशोधारथयूथपानां गाण्डीवधन्वोपरतारिरास्ते अलक्षितो यच्छरकूटगूढो मायाकिरातो गिरिशस्तुतोष यमावुतस्वित्तनयौ च माद्र्याः पार्थैर्वृतौ पक्ष्मभिरक्षिणीव रेमात उद्धृत्य मृधे स्वरिक्थं सुधां सुपर्णाविव वज्रिवक्त्रात् अहो पृथापि ध्रियतेऽर्भकार्थे राजर्षिवर्येण विनापितेन यस्त्वेकवीरोऽतिरथो विजिज्ञे धनुर्द्वितीयः ककुभश्च तस्रः सौम्यानुशोचे तमधः पतन्तं भ्रात्रे परेताय विदुद्रुहेयः निर्यापितो येन सुहृत्स्वपुर्या अहं स्वपुत्रान् समनुव्रतेन सोऽहं हरेर्मर्त्यविडम्बनेन दृशो नृणां चालयतो विधातुः नान्योपलक्ष्यः पदवीं प्रसादाच्चरामि पश्यन् गतविस्मयोऽत्र नूनं नृपाणां त्रिमदोत्पथानां महीं मुहुश्चालयतां च मूभिः वधात् प्रपन्नार्तिजिहीर्षयेषो ह्युपैक्षताघं भगवान् कुरूणाम् अजस्य जन्मोत्पथनाशनाय कर्माण्यकर्तुर्ग्रहणाय पुंसाम् न त्वन्यथा कोर्हति देहयोगं परो गुणानामुत कर्मतन्त्रम् तस्य प्रपन्नाखिललोकपानाम् अवस्थितानाम् अनुशासने स्वे अर्थाय जातस्य यदुष्वजस्य वार्तां सखे कीर्तयतीर्थकीर्तेः शुक उवाच इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयाम् प्रतिवक्तुं न चोत्सेहे औत्कण्ठ्यात् स्मारितेश्वरः यः पञ्चहायनो मात्रा प्रातराशाय याचितः नैच्छत्तद्रचयन् यस्य सपर्यां बाललीलया
स कथं सेवया तस्य कालेन जरसङ्गतः पृष्टो वार्तां प्रतिब्रूयाद्भर्तुः पादावनुस्मरन् समुहूर्तमभूत्तूष्णीं कृष्णाङ्घ्रिसुधया भृशम् तीव्रेण भक्तियोगेन निमग्नः साधु निर्वृतः पुलकोद्भिन्न सर्वाङ्गो मुञ्चन्मीलदृशाश्रुसः पूर्णार्थो लक्षितस्तेन स्नेहप्रसरसम्प्लुतः शनकैर्भगवल्लोकान् नृलोकं पुनरागतः विमृज्य नेत्रे विदुरं प्रत्याहोद्धव उत्स्मयन् धव उवाच कृष्णद्युमणिनिं लोचे गीर्णेष्वजगरेणः किन्नु नः कुशलं ब्रूयाङ्गतः श्रीषु यदुष्वहम् दुर्भगो बतलोकोऽयं यदवो नितरामपि ये संवसन्तो न विदुर्हरिं मीना यथाम्भसि इङ्गितज्ञाः पुरप्रौढा एकारामाश्च सात्वताः सात्वता मृषभं सर्वे भूता वा सममं सत देवस्य मायया स्पृष्टा ये चान्ये असदाश्रयाः भ्राम्यते धीर्न तद्वाक्यैरात्मन्युक्तामलात्मनाम् प्रदर्श्यातप्ततपसामवितृप्तदृशान् नृणाम् आदायान्तरधाद्यस्तु स्वबिम्बं लोकलोचनम् यन्मर्त्यलीलौपयिकं स्वयोगमायाबलं दर्शयता गृहीतम् विस्मापनं स्वस्य च सौभगर्धेः परं पदं भूषणभूषणाङ्गम् यद्धर्मसूनोर्बत राजसूये निरीक्ष्य दृक्स्वस्त्ययनं त्रिलोकः कार्त्स्येन चात्रोपगतं विधातुरर्वाक्सृतौ कौशलमित्यमन्यत यस्यानुरागप्लुतः सरासलीलावलोकप्रतिलब्धमानाः व्रजस्त्रियो दृग्भिरनुप्रवृत्तधियोऽवतस्थुः किल कृत्यशेषाः स्वशान्तरूपेष्वितरैश्च रूपैरभ्यर्द्यमानेष्वनुकम्पितात्मा परावरेशो महदंशयुक्तो ह्यजोऽपि जातो भगवान् यथाग्निः मां खेदयत्येतदजस्य जन्म विडम्बनं यद्वसुदेवगेः व्रजे च वासोरिभयादिव स्वयं पुराद्व्यवात्सीद्यदनन्तवीर्यः दुनोति चेतस्मरतो ममैतद्यदाह पादावभिवन्द्य पित्रोः ताताम्बकं सादुरुकम्पितानां प्रसीदतन्नो कृतनिष्कृतीनाम् को वा अमुष्याङ्घ्रिसरोजरेणुं विस्मर्तुमीशेत पुमान् विजिघ्रन् यो विस्फुरद्भ्रुवविटपेन भूमेर्भारं कृतान्तेन तिरश्चकार दृष्टा भवद्भिर्ननु राजसूये चैद्यस्य कृष्णं द्विषतोऽपि सिद्धिः यां योगिनः संस्पृहयन्ति सम्यग्योगेन कस्तद्विरहं सहेत तथैव चान्ये नरलोकवीराय आहवे कृष्णमुखारविन्दम् नेत्रैः पिबन्तो नयनाभिरामं पार्थास्त्रपूताः पदमापुरस्य स्वयं त्वसाम्यातिशयस्त्र्यधीशः स्वाराज्यलक्ष्म्याप्तसमस्तकामः बलिं हरद्भिः सुरलोकपालैः किरीटकोट्येडितपादपीठः तत्तस्य कैङ्कर्यमलं भृतान्नो विग्लापयत्यङ्गयदुग्रसेनम् तिष्ठन्निषण्णं परमेष्ठिधिष्ण्येऽन्यबोधयद्देव निधारयेति अहो बकीयं स्तनकालकूटं जिघांसया पाययदप्यसाध्वी लेभे गतिं धात्युचितान् ततोऽन्यङ्कं वा दयालुं शरणं व्रजेम मन्ये सुरान् भागवतां स्त्र्यधीशे संरम्भमार्गाभिनिविष्टचित्तान् ये संयुगे चक्षततार्क्ष्यपुत्रस्यांसे सुनाभायुधमापतन्तम् वसुदेवस्य देवक्याञ्जातो भोजेन्द्रबन्धने चिकीर्षुर्भगवाञ्छर्म अब्जजेनाभियाचितः ततोऽनन्दव्रजमितः पित्रा कंसाद्विबिभ्यता एकादशसमास्तत्र गूढार्चिः सबलो वसत् परीतो वत्सपैर्वत्सांश्चारयन् व्यचरद्धरिः यमुनोपवने कूजद्विजसङ्कुलिताङ्घ्रिपे कौमारादर्शयंश्चेष्टाः प्रेक्षणीया व्रजौकसाम्
रुदन्निवहसन्मुग्धो बालसिंहावलोकनः स एव गोकुलं लक्ष्म्या निकेतं सितगोवृषम् चारयन्ननुगान् गोपान् रणद्वेणुररीरमत् प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः लीलया व्यनुदत्तांस्तान् बालः क्रीडनकानिव विपन्नान् विषपानेन निगृह्य भुजगाधिपम् स्थाप्यापाययद्गावस्तत्तोऽयं प्रकृतिस्थितम् अयाजयद्गोसवेन गोपराजन् द्विजोत्तमैः वित्तस्य चोरुभारस्य चिकीर्षन् सद्व्ययं विभुः वर्षतीन्द्रे व्रजः कोपाद्भग्नमानेति विह्वले गोत्रलीलातपत्रेण त्रातो भद्रानुगृह्णता शरच्छशिखरैर्मृष्टं मानयन् रजनीमुखम् गायन् कलपदं रेमे स्त्रीणां मण्डलमण्डनः धव उवाच ततः स आगत्य पुरीं स्वपित्रोश्चिकीर्षयाशां बलदेवसंयुतः निपात्य तुङ्गाद्रिपुयूथनाथं हतं व्यकर्षद्व्यसुमोजसोर्व्याम् सान्दीपिनेः सकृत्प्रोक्तं ब्रह्माधीत्य सविस्तरम् तस्मै प्रादाद्वरं पुत्रं मृतं पञ्चजनोदरात् समाहुता भीष्मककन्यया ये श्रियः सवर्णेन जिहीर्षयैषाम् गान्धर्ववृत्त्या मिषतां स्वभागं जह्रे पदं मूर्ध्नि दधत्सुपर्णः ककुद्मतो विद्धनसो दमित्वा स्वयंवरेनाग्नजितीमुवाह ताङ्ग्नमानानभिगृध्यतोऽज्ञान् जघ्ने क्षतः शस्त्रभृतश्च शस्त्रैः प्रियं प्रभुर्ग्राम्य इव प्रियाया विधित्सुरार्च्छद्युतरुं यदर्थे वज्राद्रवत्तं सगणोरुषान्धस्वार्थे पुरा तैर्यमया च तानतः सुतं वृधे स्वं वपुषाग्रसन्तं दृष्ट्वा सुनाभोन्मथितं धरित्र्याः आमन्त्रितस्तत्तनयाय शेषं दत्त्वा तदन्तः पुरमाविवेश तत्राहृतास्ता नरदेवकन्याः कुजेन दृष्ट्वा हरिमार्तबन्धुम् उत्थाय सद्यो जगृहुः प्रहर्षव्रीडानुरागप्रहितावलोकैः आसां मुहूर्तयेकस्मिन्नानागारेषु योषिताम् सविधिं जगृहे पाणिं पुरुरूपः स्वमायया तास्वपत्यान्यजनयदात्मतुल्यानि सर्वतः एकैकस्यान् दश प्रकृतेर्विबुभूषया कालमागधशाल्वादीननीकैरुन्धतः पुरम् अजीघनत्स्वयं दिव्यं स्वपुंसान् तेज आदिशन् शम्बरं विविधं बाणं मुरं बल्वलमेव च अन्यांश्च दन्तवक्रादीनवधीत्कांश्च घातयन् अथ ते भ्रातृपुत्राणां पक्षयोः पतितान् नृपान् चचालभूः कुरुक्षेत्रं येषामापततां बलैः सकर्णदुःशासनसौबलानां कुमन्त्रपाकेन हतश्रियायुषम् सुयोधरं सानुचरं शयानं भग्नोरुमुर्व्यां सदनन्दपश्यन् कियान् भुवोऽयं क्षपितोरुभारो यद्द्रोणभीष्मार्जुनभीमशल्यैः अष्टादशाक्षौहिणिको मदंशैरास्ते बलं दुर्विषहं यदूनाम् मिथो यदैषां भविता विवादो माध्व्यामदात्ताम्रविलोचनानां नैषां वधोपाय इयानतोऽन्यो मय्युद्यतेऽन्तर्दधते स्वयं स्म एवं सञ्चिन्त्य भगवान् स्वाराज्ये स्थाप्य धर्मजम् नन्दयामास सुहृदः साधूनां वर्त्मदर्शयन् उत्तरायान् धृतः पूरोर्वंशः साध्वभिमन्युना स वै द्रौण्यस्त्रसञ्छिन्नः पुनर्भगवता धृतः अयाजयद्धर्मसुतमश्वमेधैस्त्रिभिर्विभुः सोऽपि क्ष्मामनुजैरक्षन् रेमे कृष्णमनुव्रतः भगवानपि विश्वात्मा लोकवेदपथानुगः कामांसिषेवे द्वार्वत्यामसक्तः साङ्ख्यमास्थितः स्निग्धस्मितावलोकेन वाचा पीयूषकल्पया
चरित्रेणानवद्येन श्रीनिकेतेन चात्मना इमं लोकममुंश्चैव रमयन् सुतरां यदून् रेमे क्षणदया दत्तक्षणस्त्रीक्षणसौहृदः तस्येत्थं रममाणस्य संवत्सरगणान् बहून् गृहमेधेषु योगेषु विरागः समजायत दैवाधीनेषु कामेषु दैवाधीनः स्वयं पुमान् को विश्रम्भेत योगेन योगेश्वरमनुव्रतः पुर्यां कदाचित् क्रीडद्भिर्यदुभोजकुमारकैः कोऽपिता मुनयश्येपुर्भगवन्मतकोविदाः ततः कतिपयैर्मासैर्वृष्णिभोजान्धकादयः ययुः प्रभासं संहृष्टा रथैर्दैवविमोहिताः तत्र स्नात्वा पितॄन् देवान् ऋषींश्चैव तदम्भसा तर्पयित्वाथ विप्रेभ्यो गावो बहुगुणा ददुः हिरण्यं रजतं शय्यां वासांस्य जिनकं बलान् हयान् रथानिभान् कन्यान् धरां वृत्तिकरीमपि अन्नञ्चोरुरसन्तेभ्यो दत्त्वा भगवदर्पणम् गोविप्रार्थासवः शूराः प्रणेमुर्भुवि मूर्धभिः धव उवाच अथ ते तदनुज्ञाता भुक्त्वा पीत्वा च वारुणीम् तया विभ्रंशितज्ञानादुरुक्तैर्मर्मपस्पृशुः तेषां मैरेयदोषेण विषमीकृतचेतसाम् निम्लोचतिरवावासीद्वेणूनामिव मर्दनम् भगवानात्ममायाया गतिं तामवलोक्य सः सरस्वतीमुपस्पृश्य वृक्षमूलमुपाविशत् अहञ्चोक्तो भगवता प्रपन्नार्तिहरेणः बदरीं त्वं प्रयाहीति स्वकुलं सञ्जिहीर्षुणा अथापि तदभिप्रेतं जानन्नहमरिन्दम पृष्ठतोऽन्वगमं भर्तुः पादविश्लेषणाक्षमः अद्राक्षमेकमासीनं विचिन्वन् दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतमकेतनम् श्यामावदातं विरजं प्रशान्तारुणलोचनम् दोर्भिश्चतुर्भिर्विदितं पीतकौशाम्बरेण च वाम ऊरावधिश्रित्य दक्षिणाङ्घ्रिसरोरुहम् अपाश्रितार्भकावस्थम् अकृशन्त्यक्तपिप्पलम् तस्मिन्महाभागवतो द्वैपायनसुहृत्सखा लोकाननुचरन् सिद्ध आससादयदृच्छया तस्यानुरक्तस्य मुनेर्मुकुन्दः प्रमोदभारानतकन्धरस्य आशृण्वतो मामनुरागहाससमीक्षया विश्रमयन्नुवाच भगवानुवाच वेदाहमन्तर् मनसीप्सितं ते ददामि यत्तद्दुरवापमन्यैः सत्रे पुरा विश्वसृजां मनूनां मत्सिद्धिकामेन वसोत्वयेष्टः स एष साधोचरमो भवानामासादितस्ते मदनुग्रहोऽयम् यन्मान् नृलोकान् रह उत्सृजन्तं दिष्ट्या ददृश्वान् विशदानुरत्या पुरा मया प्रोक्तमजायनाभ्ये पद्मे निषण्णाय ममादिसर्गे ज्ञानं परं मन्महिमावभासं यत्सूरयो भागवतं वदन्ति इत्यादरोक्तः परमस्य पुंसः प्रतीक्षणानुग्रहभाजनोऽहम् स्नेहोत्थरो मा स्खलिताक्षरस्तं मुञ्चन् शुचः प्राञ्जलिराबभाषे धव उवाच कोऽन्वीशते पादसरोजभाजां सुदुर्लभोऽर्थेषु चतुर्ष्वपीह तथापि नाहं प्रवृणोमि भूमन् भवत्पदाम्भोजनिषेवणोत्सुकः कर्माण्यनीहस्य भवो भवस्य ते दुर्गाश्रयोऽथारिभयात् पलायनम् कालात्मनो यत्प्रमदायुताश्रयः स्वात्मन् रतेः खिद्यति धीर्विदामपि मन्त्रेषु मां वा उपहूय यत्त्वमकुण्ठिताखण्डसदात्मबोधः पृच्छेः प्रभो मुग्ध इवाप्रमत्तस्तन्नो मनो मोहयतीव देव ज्ञानं परं स्वात्मरहः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम्
अपि क्षमन्नो ग्रहणाय भर्तर्वेदाञ्जसा यद्वृजिनन्तरेम इत्यावेदितहार्दाय मह्यं स भगवान् परः आदिदेशारविन्दाक्ष आत्मनः परमां स्थितिम् स एवमाराधितपादतीर्थादधीततत्त्वात्मविबोधमार्गः प्रणम्य पादौ परिवृत्य देवमिहागतोऽहं विरहातुरात्मा सोऽहं त्वद्दर्शनाह्लादवियोगार्तियुतः प्रभो गमिष्ये दयितन्तस्य बदर्याश्रममण्डलम् यत्र नारायणो देवो नरश्च भगवान् ऋषिः मृदुतीव्रं तपो दीर्घं ते पाते लोकभावनौ शुक उवाच इत्युद्धवादुपाकर्ण्य सुहृदान् दुःसहं वधम् ज्ञानेनाशमयत्क्षत्ता शोकमुत्पतितं बुधः सतं महाभागवतं व्रजन्तं कौरवर्षभः विश्रम्भादभ्यधत्तेदं मुख्यं कृष्णपरिग्रहे विदुर उवाच ज्ञानं परं स्वात्मरहः प्रकाशं यदाह योगेश्वर ईश्वरस्ते वक्तुं भवान्नोर्हति यद्धि विष्णोर्भृत्या स्वभृत्यार्थकृतश्चरन्ति धव उवाच ननु ते तत्त्वसम्राद्धऋषिः कौशारवोऽन्ति मे साक्षाद्भगवतादिष्टो मर्त्यलोकं जिहासता सूत उवाच इति सह विदुरेण विश्वमूर्तेर्गुणकथया सुधया प्लुतोरुतापः क्षणमिव पुलिने यमस्वसुस्तां समुषित औपगविर्निशान्ततोगात् राजोवाच निधनमुपगतेषु वृष्णिभोजेष्वधिरथयूथपयूथपेषु मुख्यः स तु कथमवशिष्ट उद्धवो यद्धरिरपि तत्यज आकृतिन्त्र्यधीशः शुक उवाच ब्रह्मशापापदेशेन कालेनामोघवाञ्छितः संवृत्य स्वकुलन्नूनं त्यक्ष्यन् देहमचिन्तयत् अस्माल्लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हत्युद्धव एवाद्धा सम्प्रत्यात्मवतां परः नोद्धवोऽन्वपि मन्यूनो यद्गुणैर्निर्जितः प्रभुः अतो मद्वत्पुनर्लोकं ग्राहयन्निह तिष्ठतु एवं त्रिलोकगुरुणा सन्दिष्टः शब्दयोनिना बदर्याश्रममासाद्य हरिमीजे समाधिना विदुरोऽप्युद्धवात् श्रुत्वा कृष्णस्य परमात्मनः क्रीडयोपात्तदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विक्लवात्मनाम् आत्मानं च कुरुश्रेष्ठ कृष्णेन मनसेक्षितम् ध्यायन् गते भागवते रुरोदप्रेमविह्वलः कालिन्द्याः कतिभिर्विद्वानहोभिर्भरतर्षभ प्रापद्यतद्युसरितं यत्र मित्रासुतो मुनिः शुक उवाच द्वारिद्युनद्या ऋषभः कुरूणां मैत्रेयमासीनमगाधबोधम् क्षत्ताभिसृत्याच्युतभावशुद्धः पप्रच्छ सौशील्यगुणातितृप्तम् विदुर उवाच सुखाय कर्माणि करोति लोको न तैः सुखं नान्यदुपारमं वा विन्देत भूयस्तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः जनस्य कृष्णाद्विमुखस्य दैवाद् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य तत्साधुवर्यादिशर्मवर्त्मसम्राधितो भगवान् येन पुंसां हृदि स्थितो यच्छति भक्तिपूते ज्ञानं स्वसत्ताधिगमं पुराणम् करोति कर्माणि कृतावतारो यान्यात्मतन्त्रो भगवांस्त्र्यधीशः यथा ससर्जाग्र इदं निरीहः संस्थाप्य वृत्तिं जगतो विधत्ते यथा पुनस्वेख इदं निवेश्य शेते गुहायां सनिवृत्तवृत्तिः
योगेश्वराधीश्वर एक एतदनुप्रविष्टो बहुधा यथासीत् क्रीडन् विधत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतान्नः सुश्लोकमौलेश्चरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथो लोकानलोकान् सह लोकपालान् अचीकृपद्यत्र हि सर्वसत्त्वनिकायभेदोऽधिकृतः प्रतीतः येन प्रजानामुत आत्मकर्मरूपाभिधानेन भिदां व्यधत्त नारायणो विश्वसृगात्मयोनिरेतच्च नो वर्णय विप्रवर्य परावरेषां भगवन् कृतानि श्रुतानि मे व्यासमुखादभीक्ष्णम् न तृप्नुमः कर्णसुखावहानां तेषामृते कृष्णकथामृतौघात् कस्तृप्नुयात्तीर्थपदोऽभिधानात् सत्रेषु वः सूरिभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातो भयप्रदाङ्गे हरतिञ्छिनत्ति मुनिर्विवक्षुर्भगवद्गुणानां सखापि ते भारतमाह कृष्णः यस्मिन्नृणां ग्राम्यसुखानुवादैर्मतिर्गृहीता न हरेः कथायाम् सा श्रद्धधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरेः सदानुस्मृतिनिर्वृतस्य समस्तदुःखाप्ययमाशु धत्ते ताञ्छोच्यशोच्यानविदोऽनुशोचे हरेः कथायां विमुखानघेन क्षिणोति देवो निमिषस्तु तेषामायुर्वृथा वादगतिस्मृतीनाम् तदस्य कौशारवशर्मदातुर्हरेः कथामेव कथासु सारम् उद्धृत्य पुष्पेभ्य इवार्तबन्धो शिवाय नः कीर्तयतीर्थकीर्तेः स विश्वजन्मस्थितिसंयमार्थे कृतावतारः प्रगृहीतशक्तिः चकारकर्माण्यतिपौरुषाणि यानीश्वरः कीर्तयतानि मह्यम् शुक उवाच स एवं भगवान् पृष्टः क्षत्राकौशारविर्मुनिः पुंसान्निःश्रेयसार्थाय तमाह बहुमानयन् मैत्रेय उवाच साधु पृष्टं त्वया साधो लोकान् साध्वनुगृह्णता कीर्तिं वितन्वता लोके आत्मनो धोक्षजात्मनः नैतच्चित्रं त्वयि क्षत्तर्बादरायणवीर्यजे गृहीतोऽनन्यभावेन यत्त्वया हरिरीश्वरः माण्डव्यशापाद्भगवान् प्रजासंयमनो यमः भ्रातुः क्षेत्रे भुजिष्यायाञ्जातः सत्यवतीसुतात् भवान् भगवतो नित्यं सम्मतः सानुगस्य हि ज्ञानोपदेशाय च मामादिशद्भगवान् व्रजन् अथ ते भगवल्लीला योगमायोपबृंहिताः विश्वस्थित्युद्भवान्तार्था वर्णयाम्यनुपूर्वशः मैत्रेय उवाच भगवानेक आसेदमग्र आत्मात्मनां विभुः आत्मेच्छानुगतो ह्यात्मा नानाशक्त्युपलक्षितः स वा एष तदा द्रष्टा नापश्यद्विश्वमेकराट् मेने सन्तमिवात्मानं सुप्तशक्तिरसुप्तदृक् सा वा एतस्य सन्द्रष्टुः शक्तिः सदसदात्मिका माया नाम महाभागययेदन्निर्ममे विभुः कालवृत्त्यान्तु मायायां गुणमय्या मधोक्षजः पुरुषेणात्मभूतेन वीर्यमाधत्तवीर्यवान् ततो भवन्महत्तत्त्वमव्यक्तात् कालचोदितात् विज्ञानात्मात्मदेहस्थं विश्वं व्यञ्जंस्तमोऽनुदन् सोऽप्यंशगुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा विश्वस्यास्य सिसृक्षया महत्तत्त्वाद्विकुर्वाणाद् अहन्तत्वमजायत कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोभवः वैकारिकस्तैजसश्च तामसश्चेत्यहन्त्रिधा अहन्तत्वाद्विकुर्वाणान्मनो वैकारिकादभूत् वैकारिकाश्च ये देवा अर्थाभिव्यञ्जनं यतः
तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादिर्यतः खं लिङ्गमात्मनः कालमायांशयोगेन भगवद्वीक्षितं नभः तामसानुसृतं स्पर्शं विकुर्वन्निर्ममे निलम् अनिलोऽपि विकुर्वाणो नभसोरुबलान्वितः ससर्जरूपतन्मात्रान् ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिर्विकुर्वत्परवीक्षितम् आधत्ताम्भोरसमयं कालमायांशयो गतः ज्योतिषाम्भोनुसंसृष्टं विकुर्वत्परवीक्षितम् महीं गन्धगुणामाधात् कालमायांशयो गतः भूतानान्नभादीनां यद्यद्भाव्यं परात्परम् तेषां परानुसंसर्गाद्यथा संख्यं गुणान् विदुः एते देवाः कला विष्णोः कालमायांशलिङ्गिनः नानात्वात् स्वक्रियानीशाः प्रोचुः प्राञ्जलयो विभुम् देवाऊचुः नतास्मते देवपदारविन्दं प्रपन्नतापोपशमातपत्रम् यन्मूलकेतायतयोञ्जसोरुसंसारदुःखं बहिरुक्षिपन्ति ऋते यदस्मिन् भव ईशजीवास्तापत्रयेणाभिहता न शर्म आत्मन् लभन्ते भगवंस्तवाङ्घ्रिच्छायांश विद्यामताश्रयेम मार्गन्ति यत्ते मुखपद्मनीडैश्छन्दस्सु पर्णैर्षयो विविक्ते यच्चाघमर्षोद्युसरिद्धरायाः परं पदं तीर्थपदः प्रपन्नाः यच्छ्रद्धया श्रुतवत्या च भक्त्या संमृज्यमाने हृदयेऽवधार्य ज्ञानेन वैराग्यबलेन धीरा व्रजन्ति यत्ते घ्रिसरोजपीठम् विश्वस्य जन्मस्थितिसंयमार्थे कृतावतारस्य पदाम्बुजन्ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसाम् यत्सानुबन्धे सति देहगेहे ममाहमित्यूढदुराग्रहाणाम् पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन्पदाब्जम् तन्त्वामसद्वृत्तिभिरक्षिभिर्ये पराहृतान्तर्मनसः परेश थो न पश्यन्त्युरुगाय नूनं यत्ते पदन्यासविलासलक्ष्म्याः पानेन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशया ये वैराग्यसारं प्रतिलभ्य बोधं यथाञ्जसा त्वापुरकुण्ठधिष्ण्यम् तथा परे त्वात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठाम् त्वामेव धीराः पुरुषं विशन्ति तेषां श्रमस्यान्न तु सेवयाते तत्ते वयं लोकसिसृक्षयाद्य त्वया विसृष्टास्त्रिभिरात्मभिर्ये सर्वे वियुक्ताः स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिकर्तवेते यावद्बलिन्ते जहरामकाले यथा वयं चान्नमदाम यत्र तथोभयेषान्त इमेह लोका बलिं हरन्तोन्नमदन्त्यमूढाः त्वन्नः सुराणामसि सान्वयानां कूटस्थ आद्यः पुरुषः पुराणः त्वन्देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविरादधेजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किन्ते त्वन्नः स चक्षुः परिदेहि शक्ता देवक्रियार्थे यदनुग्रहेण ऋषिरुवाच इति तासां सुशक्तीनामसतीनां समेत्य सः प्रसुप्तलोकतन्त्राणान्निशम्य गिरमीश्वरः कालसंज्ञान् ततो मायां बिभ्रच्छक्तिमुरुक्रमः त्रयोविंशतितत्त्वानां गणं युगपदाविशत् सोऽनुप्रविष्टो भगवान् चेष्टारूपेण तं गणम् भिन्नं संयोजयामास सुप्तं कर्म प्रबोधयन् प्रबुद्धकर्मा दैवेन त्रयोविंशतिको गणः प्रेरितो जनयत् स्वाभिर्मात्राभिरभिपूरुषम् परेणाविशता स्वस्मिन्मात्रया विश्वसृग्गणः चुक्षोभान्योन्यमासाद्य यस्मिन् लोकश्चराचरः
हिरण्मयः स पुरुषः सहस्रपरिवत्सरान् आण्डकोश उवासाप्सु सर्वसत्त्वोपबृंहितः स वै विश्वसृजाङ्गर्भो दैवकर्मात्मशक्तिमान् विबभाजात्मनात्मानमेकधा दशधा त्रिधा एष ह्यशेषसत्त्वानामात्मांशः परमात्मनः आद्योऽवतारो यत्रासौ भूतग्रामो विभाव्यते साध्यात्मं साधिदैवं च साधिभूतमिति त्रिधा विराट्प्राणो दशविध एकधा हृदयेन च स्मरन् विश्वसृजामीशो विज्ञापितमधोक्षजः विराजमतपत्स्वेन तेजसैषां विवृद्धये अथ तस्याभितप्तस्य कतिचायतनानिह निरभिद्यन्तदेवानान्तानि मे गदतः शृणु तस्याग्निरास्यन्निर्भिन्नं लोकपालो विशत्पदम् वाचा स्वांशेन वक्तव्यं ययासौ प्रतिपद्यते निर्भिन्नन्तालुवरुणो लोकपालो विशद्धरेः जिह्वयांशेन चरसान्ययासौ प्रतिपद्यते निर्भिन्ने अश्विनौ नासे विष्णोराविशतां पदम् घ्राणेनांशेन गन्धस्य प्रतिपत्तिर्यतो भवेत् निर्भिन्ने अक्षिणी त्वष्टा लोकपालो विशत्प्रभोः चक्षुषांशेन रूपाणां प्रतिपत्तिर्यतो भवेत् निर्भिन्नान्यथ चर्माणि लोकपालो निलो विशत् प्राणेनांशेन संस्पर्शं येनासौ प्रतिपद्यते कर्णावस्य विनिर्भिन्नौ धिष्ण्यं स्वं विविशुर्दिशः श्रोत्रेणांशेन शब्दस्य सिद्धिं येन प्रपद्यते त्वचमस्य विनिर्भिन्नां विविशुर्धिष्ण्यमोषधीः अंशेन रोमभिः कण्डुं यैरसौ प्रतिपद्यते मेढ्रन्तस्य विनिर्भिन्नं स्वधिष्ण्यङ्क उपाविशत् रेतसांशेन येनासावानन्दं प्रतिपद्यते गुदं पुंसो विनिर्भिन्नं मित्रो लोकेश आविशत् पायुनांशेन येनासौ विसर्गं प्रतिपद्यते हस्तावस्य विनिर्भिन्ना विन्द्रस्वर्पतिराविशत् वार्तयांशेन पुरुषो यया वृत्तिं प्रपद्यते पादावस्य विनिर्भिन्नौ लोकेशो विष्णुराविशत् गत्या स्वांशेन पुरुषो यया प्राप्यं प्रपद्यते हृदयं चास्य निर्भिन्नं चन्द्रमाधिष्ण्यमाविशत् मनसांशेन येनासौ विक्रियां प्रतिपद्यते आत्मानं चास्य निर्भिन्नं वाचस्पतिरुपाविशत् बुद्ध्या स्वांशेन येनासौ निश्चयं प्रतिपद्यते अहं चास्य विनिर्भिन्नमभिमानो विशत्पदम् कर्त्रा स्वांशेन येनासौ कर्तव्यं प्रतिपद्यते सत्त्वं चास्य विनिर्भिन्नं महान्धिष्ण्यमुपाविशत् चित्तेनांशेन येनासौ विज्ञानं प्रतिपद्यते शीर्ष्णोऽस्यद्यौर्धरापद्भ्यां खन्नाभेरुदपद्यत गुणानां वृत्तयो येषु प्रतीयन्ते सुरादयः औत्पत्तिकेन सत्त्वेन दिवं देवाः प्रपेदिरे धरां रजस्वभावेन पणयो ये च ताननु तार्तीयेन स्वभावेन भगवन्नाभिमाश्रिताः उभयोरन्तरं व्योम ये रुद्रपार्षदागणाः मुखतो वर्तत ब्रह्मपुरुषस्य कुरुद्वः यत्रोन्मुखत्वाद्वर्णानां मुख्यो भूद्ब्राह्मणो गुरुः बाहुभ्यो वर्तत क्षत्रं क्षत्रियस्तदनुव्रतः यो जातस्त्रायते वर्णान् पुरुषान् कण्टकक्षतात् विशो वर्तन्त तस्योर्वोर्लोकवृत्तिकरीर्विभोः वैश्यस्तदुद्भवो वार्तान् नृणां यः समवर्तयत् पद्भ्यां भगवतो जज्ञे शुश्रूषा कर्मसिद्धये तस्याञ्जातः पुरा शूद्रो यदृत्या तुष्यते हरिः एते वर्णाः स्वधर्मेण यजन्ते स्वगुरुं हरिम्
श्रद्धयात्मविशुद्ध्यर्थं यज्जाताः सहवृत्तिभिः एतत् क्षत्तर्भगवतो दैवकर्मात्मरूपिणः कः श्रद्दध्यादुदाहर्तुं योगमायाबलोदयम् अथापि कीर्तयाम्यङ्गयथामति यथा श्रुतम् कीर्तिं हरे स्वां संस्कर्तुं गिरमन्याभिधां सतीम् एकान्तलाभं वचसोऽनुपुंसः सुश्लोकमौलेर्गुणवादमाहुः श्रुतेश्च विद्वद्भिरुपाकृतायाः कथासुधाया उत सम्प्रयोगः आत्मनो वसितो वत्समहिमा कविनादिना संवत्सरसहस्रान्ते धिया योगविपक्वया अतो भगवतो माया मायिनामपि मोहिनी यत्स्वयं चात्मवर्त्मात्मा न वेद किमुतापरे यतो प्राप्य निवर्तन्ते वाचश्च मनसा सह अहञ्चान्य इमे देवास्तस्मै भगवते नमः एवं ब्रुवाणं मैत्रेयं द्वैपायनसुतो बुधः प्रीणयन्निव भारत्या विदुरः प्रत्यभाषत विदुर उवाच ब्रह्मन् कथं भगवतश्चिन्मात्रस्याविकारिणः लीलया चापि युज्येरन्निर्गुणस्य गुणाः क्रियाः क्रीडायामुद्यतोऽर्हस्य कामञ्चिक्रीडिशान्यतः स्वतस्तृप्तस्य तु कथं निर्वृतस्य सदात्मनः अस्राक्षीद्भगवान् विश्वं गुणमय्यात्ममायया तथा संस्थापयत्येतद्भूयः प्रत्यभिधास्यति देशतः कालतो योऽसावस्थातः स्वतोऽन्यतः अविलुप्तावबोधात्मा स युज्येताजया कथम् भगवानेष एवैकः सर्वक्षेत्रेष्वस्थितः अमुष्य दुर्भगत्वं वा क्लेशो वा कर्मभिः कुतः एतस्मिन्मे मनो विद्वन् खिद्यते ज्ञानसङ्कटे तन्नः पराणुद विभो कश्मलं मानसं महत् शुक उवाच स इत्थञ्चोदितः क्षत्रा तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवच्चित्तस्मयन्निवगतस्मयः मैत्रेय उवाच सेयं भगवतो माया न्याय्यं येन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुत बन्धनम् यथार्थेन विना मुष्य पुंस आत्मविपर्ययः प्रतीयत उपद्रष्टुः स्वशिरश्छेदनादिकः यथा जले चन्द्रमसः कम्पादिस्तत्कृतो गुणः दृश्यते सन्नपि द्रष्टुरात्मनो नात्मनो गुणः स वै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह यदेन्द्रियोपरामार्थो दृष्टात्मनि परे हरौ विलीयन्ते तदा क्लेशाः संसुप्तस्येव कृत्स्नशः अशेषसङ्क्लेशशमं विधत्ते गुणानुवादश्रवणं मुरारेः किं वा पुनस्तच्चरणारविन्दपरागसेवारतिरात्मलब्धा विदुर उवाच सञ्छिन्नः संशयो मह्यं तव सूक्तासिना विभो उभयत्रापि भगवन्मनो मे सम्प्रधावति साधु तद्व्याहृतं विद्वन्नात्ममायायनं हरेः आभात्य पार्थं निर्मूलं विश्वमूलं न यद्बहिः यश्च मूढतमो लोके यश्च बुद्धेः परं गतः तावुभौ सुखमेधेते क्लिश्यत्यन्तरितो जनः अर्थाभावं विनिश्चित्य प्रतीतस्याप्यनात्मनः ताञ्चापि युष्मच्चरणसेवयाहं पराणुदे यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिरासो भवेत्तीव्रः पादयोर्व्यसनार्दनः दुरापाह्यल्पतपसः सेवा वैकुण्ठवर्त्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दनः सृष्ट्वाग्रे महदादीनि सविकाराण्यनुक्रमात्
तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः यमाहुराद्यं पुरुषं सहस्राङ्घ्यूरुबाहुकम् यत्र विश्व इमे लोकाः सविकाशं समासते यस्मिन् दशविधः प्राणस्येन्द्रियार्थेन्द्रियस्त्रिवृत् त्वयेरिता यतो वर्णास्तद्विभूतिर्वदस्व नः यत्र पुत्रैश्च पौत्रैश्च नप्तृभिः सह गोत्रजैः प्रजाविचित्रा कृतय आसन् याभिरिदन्ततम् प्रजापतीनां सपतिश्चक्रुपेकान् प्रजापतीन् सर्गांश्चैवानुसर्गांश्च मनून्मन्वन्तराधिपान् एतेषामपि वंशांश्च वंशानुचरितानि च उपर्यधश्च ये लोका भूमेर्मित्रात्मजासते तेषां संस्थां प्रमाणं च भूर्लोकस्य च वर्णय तिर्यं मानुषदेवानां सरीसृपपतत्रिणां वदनः सर्गसंव्यूहं गर्भस्वेदद्विजोद्भिदां गुणावतारैर्विश्वस्य सर्गस्थित्यप्ययात्मनः सृजतः श्रीनिवासस्य व्याचक्ष्वोदारविक्रमम् वर्णाश्रमविभागांश्च रूपशीलस्वभावतः ऋषीणां जन्मकर्माणि वेदस्य च विकर्षणम् यज्ञस्य च वितानानि योगस्य च पथः प्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा भगवत्स्मृतम् पाषण्डपथवैषम्यं प्रतिलोमनिवेशनम् जीवस्य गतयो याश्च यावर्तिर्गुणकर्मजाः धर्मार्थकाममोक्षाणान्निमित्तान्यविरोधतः वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्वमेव च ग्रहनक्षत्रताराणां कालावयवसंस्थितिम् दानस्य तपसो वापि यच्चेष्टापूर्तयोः फलम् प्रवासस्थस्य यो धर्मो यश्च पुंस उतापदी येन वा भगवांस्तुष्येद्धर्मयो निर्जनार्दनः सम्प्रसीदति वा येषामेतदाख्याहि मे नघ अनुव्रतानां शिष्याणां पुत्राणां च द्विजोत्तमा अनापृष्टमपि ब्रूयुर्गुरवो दीनवत्सलाः तत्त्वानां भगवंस्तेषां कतिधा प्रतिसङ्क्रमः तत्रेमङ्क उपासीरन्क उस्विदनुषेरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तद्गुरुशिष्यप्रयोजनम् निमित्तानि च तस्येह प्रोक्तान्यनघसूरिभिः स्वतो ज्ञानं कुतः पुंसां भक्तिर्वैराग्यमेव वा एतान्मे पृच्छतः प्रश्नान् हरेः कर्मविवित्सया ब्रूहि मेऽन्धस्य मित्रत्वादजया नष्टचक्षुषः सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानघ जीवाभयप्रदानस्य न कुर्वीरन् कलामपि श्रीशुक उवाच स इत्थमापृष्टपुराणकल्पः कुरु प्रधानेन मुनिप्रधानः प्रवृद्धहर्षो भगवत्कथायां सञ्चोदितस्तं प्रहसन्निवाह मैत्रेय उवाच सत्सेवनीयो बत पूर्ववंशो यल्लोकपालो भगवत्प्रधानः बभूविथेहाजितकीर्तिमालां पदे पदे नूतनयस्य भीक्ष्णम् सोऽहनृणां क्षुल्लसुखाय दुःखं महद्गतानां विरमाय तुभ्यं प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्वं विवित्सवस्तत्त्वमतः परस्य कुमारमुख्या मुनयोन्वपृच्छन् स्वमेव धिष्ण्यं बहुमानयन्तं यं वासुदेवाभिधमामनन्ति प्रत्यग्धृताक्षाम्बुजकोशमीषदुन्मीलयन्तं विबुधोदयाय स्वर्धुन्युदारैः स्वजटाकलापैरुपस्पृशन्त्यश्चरणोपधानम्
पद्मं यदर्चन्त्य हि राजकन्याः सप्रेमनाना बलिभिर्वरार्हाः मुहुर्गृणन्त्यो वचसानुरागस्खलत्पदेनाश्च कृतानि तज्ञाः किरीटसाहस्रमणिप्रवेकप्रद्योतितोद्दामफणासहस्रम् प्रोक्तं किलैतद्भगवत्तमेन निवृत्तिधर्माभिरतायतेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायनः पारमहंस्य मुख्यो विवक्षमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेन्विताय पराशरायाथ बृहस्पतेश्च प्रोवाच मह्यं सदयालुरुक्तो मुनिः पुलस्त्येन पुराणमाद्यम् सोऽहन्त वै तत्कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदप्लुतं विश्वमिदं तदासीद्यन्निद्रया मीलितदृन्यमीलयत् अहीन्द्रतल्पेऽधिशयान एकः कृतक्षणः स्वात्मरतावनीहः सोऽन्तः शरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयाणः उवास तस्मिन् सलिले पदे स्वे यथा नलो दारुणिरुद्धवीर्यः चतुर्युगानां च सहस्रमप्सु स्वपंस्तयोदीरितया स्वशक्त्या कालाख्यया सादितकर्मतन्त्रो लोकानपीमान् ददृशे स्वदेहे तस्यात्मसूक्ष्माभिनिविष्टदृष्टेरन्तर्गतोऽर्थो रजसा तनीयान् गुणेन कालानुगतेन विद्धः शुष्यंस्तदाभिद्यतनाभिदेशात् सपद्मकोशः सहसोदतिष्ठत्कालेन कर्म प्रतिबोधितेन स्वरोचिषा तत्सलिलं विशालं विद्योतयन्नर्क इवात्मयोनिः तल्लोकपद्मं सौ एव विष्णुः प्राविविशत् सर्वगुणावभासम् तस्मिन् स्वयं वेदमयो विधाता स्वयं भुवं यं प्रवदन्ति सोऽभूत् तस्यां स चाम्भोरुहकर्णिकायाम् अवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रश्चत्वारि भेजेऽनुदिशं मुखानि तस्माद्युगान्तश्वसनावघूर्णमहोर्मिचक्रात् सलिलाद्विरूढम् अथाश्रितः कञ्जमुलोकतन्त्रन्नात्मानमद्धा विददादिदेवः क एष योऽसावहमब्जपृष्ठ एतत्कुतो वाब्जमनन्यदप्सु अस्ति ह्यधस्तादिह किञ्चनैतदधिष्ठितं यत्र सतानुभाव्यम् स इत्थमुद्वीक्ष्य तदब्जनालनालीभिरन्तर्जलमाविवेश नार्वागतस्तत्खरनालनालीः स वै विचिन्वंस्तदविन्दताजः तमस्य पारे विदुरात्मसर्गं विचिन्वतो भूत्सुमहांस्त्रिनेमिः यो देहभाजां भयमीरयाणः परिक्षिणोत्यायुरजस्य हेतिः ततो निवृत्त्या प्रतिलब्धकाष्ठः स्वधिष्ण्यमास्थाय पुनः स देवः शनैर्जितश्वासनिवृत्तचित्तोऽन्यशीददारूढसमाधियोगः कालेन सोजः पुरुषायुषाभिप्रवृद्धयोगेन विरूढबोधः स्वयं तदन्तरहृदयेव भातम् अपश्यतापश्यत यन्न पूर्वम् मणालगौरायतशेषभोगपर्यङ्क एकं पुरुषं शयानम् फणासहस्रायुतमूर्धरत्नद्युभिर्हतध्वान्तयुगान्ततो ये प्रेक्षां क्षिपन्तं हरितोपलाद्रे सन्ध्याभ्नीवेरुरुक्ममूर्ध्नः रत्नोदधेरोषधिसौमनस्य वनस्रजो वेणुभुजाङ्घ्रिपाङ्घ्रेः आयामतो विस्तरतः समानदेहेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणां शुकानां कृतश्रियोपाश्रितदिव्यवेषम् पुंसां स्वकामाय विविक्तमार्गैरभ्यर्चतां कामदुघाङ्घ्रिपद्मम् प्रदर्शयन्तं कृपया नखेन्दुमयूखभिन्नाङ्गुलिचारुपत्रम् मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन शोणायितेनाधरबिम्बभासा प्रत्यर्हयन्तं सुनसेन सुभ्रवा कदम्बकिञ्जल्कपिशङ्गवाससा स्वलङ्कृतं मेखलया नितम्बे हारेण चानन्तधनेन वत्स श्रीवत्सवक्षस्थलवल्लभेन
परार्घ्यकेयूरमणिप्रवेकपर्यस्तदोर्दण्डसहस्रशाखम् अव्यक्तमूलं भुवनाघ्रिपेन्द्रमहीन्द्रभोगैरधिवीतवल्कम् चराचरौको भगवन्महीध्रमहीन्द्रबन्धुं सलिलोपगूढम् किरीटसाहस्रहिरण्यशृङ्गम् आविर्भवत्कौस्तुभरत्नगर्भम् निवीतमाम्नाय मधुव्रतश्रिया स्वकीर्तिमय्या वनमालया हरिम् सूर्येन्दुवायुवग्न्यगमत्रिधामभिः परिक्रमत्प्राधनिकैर्दुरासदम् तर्ह्येव तन्नाभिसरः सरोजम् आत्मानमम्भश्वसनं वियच्च ददर्श देवो जगतो विधाता नातः परं लोकविसर्गदृष्टिः स्वकर्मबीजं रजसोपरक्तः प्रजास्य सृक्षन्नियदेव दृष्ट्वा अस्तौ द्विसर्गाभिमुखस्तमीशमव्यक्तवर्त्मन्यभिवेशितात्मा ब्रह्मोवाच ज्ञातोऽसि मेद्य सुचिरान्ननु देहभाजान्न ज्ञायते भगवतो गतिरित्यवद्यम् नान्यत्वदस्ति भगवन्नपि तत्त्वशुद्धं मायागुणव्यतिकराद्यदुरुर्विभासि रूपं यदेतदवबोधरसोदयेन शश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतमवतारशतैकबीजं यन्नाभिपद्मभवनादहमाविरासम् नातः परं परमयद्भवतः स्वरूपम् आनन्दमात्रमविकारमविद्धवर्चः पश्यामि विश्वसृजमेकमविश्वमाद्यं भूतेन्द्रियात्मकमदस्त उपाश्रितोऽस्मि यद्वा इदं भुवनमङ्गलमङ्गलाय ध्यानात्मनो दर्शितन्त उपासकानां तस्मै नमो भगवते नु विधेम तुभ्यं यो नादृतो निरयभाग्भिरसत्प्रसङ्गैः ये तु त्वदीयचरणाम्बुजकोशगन्धं जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतम् भक्त्या गृहीतचरणः परया च तेषान्नापैषि नाथ हृदयाम्बुरुहात् स्वपुंसाम् तावद्भयन्द्रविणगेह सुहृन्निमित्तं शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममेत्यसदवग्रह आर्तिमूलं यावन्न तेऽङ्घ्रिमभयं प्रवृणीतलोकः दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनाद्विमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवाय दीना लोभाभिभूतमनसो कुशलानि शश्वत् क्षुत्रिधातुभिरिमा मुहुरर्द्यमानाः शीतोष्णवातवर्षैरितरेतराच्च कामाग्निनाच्युतरुषा च सुदुर्भरेण सम्पश्यतो मन उरुक्रमसीदते मे यावत्पृथक्त्वमिदमात्मन इन्द्रियार्थं मायाबलं भगवतो जन ईश पश्येत् तावच्च संसृतिरसौ प्रतिसङ्क्रमेतव्यर्थापि दुःखनिवहं वहति क्रियार्था अध्याहृतार्थकरणानिशि निश्चयाना नानामनोरथधियः क्षणभङ्गनिद्राः दैवाद्धतार्थरचना ऋषयोऽपि देवयुष्मत्प्रसङ्गविमुखा इह संसरन्ति त्वद्भावयोगपरिभावितः हृत्सरोजा ये सच्छ्रुतेक्षितपथा ननु नाथ पुंसाम् यद्यद्धियात उरुगाय विभावयन्ति तत्तद्वपुः प्रणयसे तदनुग्रहाय नातिप्रसीदसि तथोपचितोपचारैराराधितः सुरगणैर्हृदि बद्धकामैः यः सर्वभूतदयया सदलभ्ययैको नानाजनेष्ववहितः सुहृदन्तरात्मा पुंसामतो विविधकर्मभिरध्वराद्यैर्दानेन चोग्रतपसा व्रतचर्यया च नाराधनं भगवतस्तव सत्क्रियार्थो धर्मोऽर्पितः कर्हिचित् क्रियते न यत्र शश्वत्स्वरूपमहसैव निपीतभेदमोहाय बोधधिषणाय नमः परस्मै विश्वोदयस्थितिलयेषु निमित्तलीलारामाय ते नम इदं चक्रुमेश्वराय यस्यावतारगुणकर्मविडम्बनानि नामानि येषु विगमे विवशा गृह्णन्ति तेनैकजन्मशमलं सहसैव हित्वा संयान्त्यपावृतमृतं तमजं प्रपद्ये यो वा अहञ्च गिरिशश्च विभुस्वयं च स्थित्युद्भवप्रलयहेतव आत्ममूलाः
भूत्वा त्रिपाद्ववृध एक उरुप्ररोहस्तस्मै नमो भगवते भुवनद्रुमाय। लोको विकर्म निरतः कुशले प्रमत्तः कर्मण्ययन् त्वदुदिते भवदर्चने स्वे। यस्तावदस्य बलवानिह जीविताशां सद्यश्छिनत्यनिमिषाय नमोऽस्तु तस्मै। यस्माद्बिभेम्यहमपि द्विपरार्धधिष्ण्यमध्यासितः सकललोकनमस्कृतं यत्। तेऽपे तपो बहुतपो वरुरुत्समानस्तस्मै नमो भगवते विसखाय तुभ्यम्। तिर्यङ् मनुष्यविबुधादिषु जीवयोनिष्वात्मेच्छयात्मकृतसेतुपरीप्सया यः। रेमे निरस्तरतिरप्युपलब्धकाष्ठस्तस्मै नमो भगवते पुरुषोत्तमाय। यो विद्ययानुपहतोऽपि दशार्धवृत्त्या निद्रामुवाह जठरीकृतलोकयात्रः। अन्तर्जले हि कशिपुस्पर्शानुकूलं भीमोर्मिमालिनिजनस्य सुखं वृवृण्वन्। यन्नाभिपद्मभवनादहमासमद्य लोकत्रयोपकरणो यदनुग्रहेण। तस्मै नमस्त उदरस्थभवाय योगनिद्रावसानविकसन्नलिने क्षणाय। सोऽयं समस्तजगतां सुहृदेक आत्मा सत्त्वेन यन्मृडयते भगवान् भगेन। तेनैव मे दृशमनुस्पृशताद्यथाहं स्रक्ष्यामि पूर्ववदिदं प्रणतप्रियोऽसौ। एष प्रपन्नवरदो रमयात्मशक्त्या यद्यत् करिष्यति गृहीतगुणावतारः। तस्मिन् स्वविक्रम इदं सृजतोऽपि चेतो युञ्जीत कर्मशमलं च यथा विजह्याम्। नाभिह्रदादिह सतोऽम्भसि यस्य पुंसो विज्ञानशक्तिरहमासमनन्तशक्तेः। रूपं विचित्रमिदमस्य विवृण्वतो मे मारीरिशिष्टनिगमस्य गिरां विसर्गः। सोऽसावदभ्रकरुणो भगवान् विवृद्धप्रेमस्मितेन नयनां बुरुहं विजृम्भन्। उत्थाय विश्वविजयाय मनोविषादं माध्व्या गिरापनयतात् पुरुषः पुराणः। मैत्रेय उवाच स्वसम्भवन्निशाम्यैवन्तपो विद्यासमाधिभिः। यावन्मनोवचस्तुत्वा विररामसखिन्नवत्। अथाभिप्रेतमालक्ष्य ब्रह्मणो मधुसूदनः। विषण्णचेतसस्तेन कल्पव्यतिकराम्भसा। लोकसंस्थानविज्ञान आत्मनः परिखिद्यतः। तमाहागाधया वाचा कश्मलं शमयन्निव। श्रीभगवानुवाच मा वेदगर्भगास्तन्द्रीं सर्ग उद्यममावह। तन्मया चोदितं ह्यग्रे यन्मां प्रार्थयते भवान्। भूयश्च तप आतिष्ठ विद्याञ्चैव मदाश्रयाम्। ताभ्यामन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्य पावृतान्। तत आत्मनियोगेन भक्तियुक्तः समाहितः। द्रष्टासि मां ततं ब्रह्मन्मयि लोकांस्त्वमात्मनि। यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितम्। प्रतिचक्षीत मां लोको जह्यात्तर्ह्येव कश्मलम्। यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः। स्वरूपेण मयोपेतं पश्यन् स्वाराज्यमृच्छति। नानाकर्मविपाकेन प्रजा बह्वीश्चिसृक्षतः। नात्मा वसीदत्यस्मिंस्ते वर्षीयान्मदनुग्रहः। ऋषिमाद्यन्न बध्नाति पापीयांस्त्वां रजो गुणः। यन्मनोमयि निर्बद्धं प्रजाः संसृजतोऽपि ते। ज्ञातोऽहं भवता त्वद्य दुर्विज्ञेयोऽपि देहिनां। यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः। तुभ्यं मद्विचिकित्सायामात्मा मे दर्शितो बहिः। नालेन सलिले मूलं पुष्करस्य विचिन्वतः। यच्चकर्थ मम स्तोत्रं मत्कथाभ्युदयाङ्कितं। यद्वा तपसि निष्ठा च स एष मदनुग्रहः। प्रीतोऽहमस्तु भद्रन्ते लोकानां विजयेच्छया। यदस्तौषीद् गुणमयन् निर्गुणं मानुवर्णयन्।
य एतेन पुमान् नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्याहं सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैर्दानैर्योगैः समाधिना राज्यन्निःश्रेयसं पुंसां मत्प्रीतिस्तत्त्वविन्मतम् अहमात्मात्मनां धातः प्रेष्ठः सन् प्रेयसामपि अतो मयि रतिं कुर्याद्देहादिर्यत्कृते प्रियः सर्ववेदमयेनेमा आत्मनात्मात्मयोगिना प्रजाः सृज यथा पूर्वं याश्च मय्यनुशेरते मैत्रेय उवाच तस्मा एवं जगत्स्रष्टा प्रधानपुरुषेश्वरः व्यज्येदं स्वेन रूपेण कञ्जनाभस्तिरो दधे विदुर उवाच तर्हि ते भगवति ब्रह्मा लोकपितामहः प्रजाः ससर्ज कतिधा दैहिकीर्मानसीर्विभुः ये च मे भगवन् पृष्टास्त्वय्यर्था बहुवित्तमा तान् वदस्वानुपूर्व्येण छिन्धिनः सर्वसंशयान् शुक उवाच एवं सञ्चोदितस्तेन क्षत्रा कौशारवो मुनिः प्रीतः प्रत्याहतान् प्रश्नान् हृदि स्थानथ भार्गव मैत्रेय उवाच विरिञ्चोऽपि तथा चक्रे दिव्यं वर्षशतं तपः आत्मन्यात्मानमावेश्य यथाह भगवानजः तद्विलोक्याब्जसम्भूतो वायुना यदधिष्ठितम् पद्ममम्भश्च तत्कालकृतवीर्येण कम्पितम् तपसा ह्येधमानेन विद्यया चात्मसंस्थया विवृद्धविज्ञानबलोऽन्यपाद्वायुं सहाम्भसा तद्विलोक्य वियद्व्यापि पुष्करं यदधिष्ठितः अनेन लोकान् प्राग्लीनान् कल्पितास्मीत्यचिन्तयत् पद्मकोशं तदाविश्य भगवान् कर्मचोदितः एकं व्यभाङ्क्षी दुरुधा त्रिधा भाव्यद्विसप्तधा एतावान् जीवलोकस्य संस्थाभेदः समासतः धर्मस्य ह्यनिमित्तस्य विपाकः परमेष्ठिनः विदुर उवाच यदात्थबहुरूपस्य हरेरद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मण्यथा वर्णयनः प्रभो मैत्रेय उवाच गुणव्यतिकराकारो निर्विशेषो प्रतिष्ठितः पुरुषस्तदुपादानमात्मानं लीलया सृजत् विश्वं वै ब्रह्म तन्मात्रं संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं कालेन व्यक्तमूर्तिना यथेदानीं तथा चाग्रे पश्चादप्येतदीदृशम् सर्गो नवविधस्तस्य प्राकृतो वै कृतश्च यः कालद्रव्यगुणैरस्य त्रिविधः प्रतिसङ्क्रमः आद्यस्तु महतः सर्गो गुणवैषम्यमात्मनः द्वितीयस्त्वहमस्तत्र द्रव्यज्ञानक्रियादयः भूतसर्गस्तृतीयस्तु तन्मात्रा द्रव्यशक्तिमान् चतुर्थ इन्द्रियः सर्गो यस्तु ज्ञानक्रियात्मकः वैकारिको देवसर्गः पञ्चमो यन्मयं मनः षष्ठस्तु तमसः सर्गो यस्त्वबुद्धिकृतः प्रभोः षडिमे प्राकृताः सर्गा वैकृतानपि मे शृणु रजो भाजो भगवतो लीलेयं हरिमेधसः सप्तमो मुख्यसर्गस्तु षड्विधस्तस्थुषाञ्चयः वनस्पत्योषधिलतास्त्वक्सारा वीरुधोद्रुमाः उत्स्रोतसस्तमः प्राया अन्तःस्पर्शाविशोषिणः तिरश्चामष्टमः सर्गः सोऽष्टाविंशद्विधो मतः अविदो भूरितमसो घ्राणज्ञाः हृद्यवेदिनः गौरजो महिषः कृष्णः सूकरो गवयोरुरुः द्विषफाः पशवश्चेमे अविरुष्ट्रश्च सत्तमा खरोऽश्वोऽश्वतरो गौरः शरभश्च मरी तथा
एते चैकशफाः क्षत्तः शृणु पञ्चनखान् पशून् श्वासृगालो वृको व्याघ्रो मार्जारः शशशल्यकौ सिंहः कपिर्गजः कूर्मो गोधा च मकरादयः कङ्कगृध्रबकश्येन भासवल्लूरबर्हिणः हंससारचक्राह्वकाकोलूकादयः खगाः अर्वाक्स्रोतस्तु नवमः क्षत्तरेकविधो नृणाम् रजोऽधिकाः कर्मपरा दुःखे च सुखमानिनः वैकृतास्त्रय एवैते देवसर्गश्च सत्तमा वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मकः देवसर्गश्चाष्टविधो विबुधाः पितरोऽसुराः गन्धर्वाप्सरसस्सिद्धा यक्षरक्षांसि चारणाः भूतप्रेतपिशाचाश्च विद्याध्राः किन्नरादयः दशैते विदुराख्याताः सर्गास्ते विश्वसृक्कृताः अतः परं प्रवक्ष्यामि वंशान् मन्वतराणि च एवं रजः प्लुतः स्रष्टा कल्पादिष्वात्मभूर्हरिः सृजत्यमोघसङ्कल्प आत्मैवात्मानमात्मना गुणव्यत्यय एतस्मिन्मायावत्वादधीशितुः न पौर्वापर्यमिच्छन्ति नद्यां भ्राम्यद्भ्रमेरिव देवासुरादयः क्षत्तः कल्पेऽस्मिन् ये प्रकीर्तिताः त एव नामरूपाभ्यामासन्मन्वन्तरान्तरे मैत्रेय उवाच चरमस्तु विशेषाणामनेकांशायुतस्तु यः परमाणुः स विज्ञेयो नृणामैक्यभ्रमो यतः सत एव पदार्थस्य स्वरूपावस्थितस्य यत् कैवल्यं परममहानविशेषो निरन्तरः एवं कालोऽप्यनुमितः सौक्ष्म्ये स्थौल्ये च सत्तमा संस्थानभुक्त्या भगवानव्यक्तो व्यक्तभुग्विभुः सकालः परमाणुर्वै यो भुङ्क्ते परमाणुताम् सतो विशेषभुग्यस्तु सकालः परमो महान् अणुर्द्वौ परमाणु स्यात्र सरेणुस्त्रयः स्मृतः जालार्करश्म्यवगतः खमेवानुपतन्नगात् त्रसरेणुत्रिकं भुङ्क्ते यः कालः सा त्रुटिः स्मृता तत्रिभागस्तु वेधः स्यात्तैस्त्रिभिस्तु लवः स्मृतः निमेषस्त्रिलवो ज्ञेय आम्नातास्ते त्रयः क्षणः क्षणान् पञ्चविदुः काष्ठां लघुता दशपञ्च च लघूनि वै समाम्नाता दशपञ्च च नाडिका ते द्वे मुहूर्तं प्रहरः षड्यामः सप्त वा नृणाम् द्वादशार्धपलोन्मानं चतुर्भिश्चतुरङ्गुलैः स्वर्णमाशैः कृतच्छिद्रं यावत् प्रस्थजलं पिबेत् यामाश्चत्वारश्चत्वारो मर्त्यानामहनी उभे पक्षः पञ्चदशाहानि शुक्लः कृष्णश्च मानद तयोः समुच्चये मासः पितॄणां तदहर्निशम् द्वौ तावृतुः षडयनं दक्षिणं चोत्तरं दिवि अयने अहनी प्राहुर्वत्सरो द्वादश स्मृतः संवत्सरशतनॄणां परमायुर्निरूपितम् ग्रहर्क्षताराचक्रस्थः परमाण्वादिना जगत् संवत्सरावसानेन पर्येत्य निमिषो विभुः संवत्सरः परिवत्सर इडावत्सर एव च अनुवत्सरो वत्सरश्च विदुरेवं प्रभाष्यते यस्सृज्य शक्तिमुरुधोच्छ्वसयन् स्वशक्त्या पुंसो भ्रमाय दिवि धावति भूतभेदः कालाख्यया गुणमयीं क्रतुभिर्वितन्वन् तस्मै बलिं हरत वत्सरपञ्चकाय विदुर उवाच पितृदेवमनुष्याणामायुः परमिदं स्मृतम् परेषां गतिमाचक्ष्वये स्युः कल्पाद्बहिर्विदः भगवान् वेदकालस्य गतिं भगवतो ननु विश्वं विचक्षते धीरा योगराद्धेन चक्षुषा मैत्रेय उवाच
कृतं त्रेता द्वापरं च कलिश्चेति चतुर्युगम् दिव्यैर्द्वादशसाहस्रैः सावधानं निरूपितम् चत्वारि त्रीणि द्वे चैकं कृतादिषु यथाक्रमम् सङ्ख्यातानि सहस्राणि द्विगुणानि शतानि च सन्ध्यांशयोरन्तरेण यः कालः शतसङ्ख्ययोः तमेवाहुर्युगं तज्ज्ञा यत्र धर्मो विधीयते धर्मश्चतुष्पान् मनुजान् कृते समनुवर्तते स एवान्येष्वधर्मेण व्येतिपादेन वर्धता त्रैलोक्याद्युगसाहस्रं बहिराब्रह्मणो दिनम् तावत्येव निशातातयन्निमीलति विश्वसृक् निशावसान आरब्धो लोककल्पोऽनुवर्तते यावद्दिनं भगवतो मनून् भुञ्जंश्चतुर्दश स्वं स्वं कालं मनुर्भुङ्क्ते साधिकां ह्येकसप्ततिं मन्वन्तरेषु मनवस्तद्वंश्या ऋषयः सुराः भवन्ति चैते युगपत्सुरेशाश्चानुये च तान् एष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्यवर्तनः तिर्यन्नृपितृदेवानां सम्भवो यत्र कर्मभिः मन्वन्तरेषु भगवान् बिभ्रत्सत्त्वं स्वमूर्तिभिः मन्वादिभिरिदं विश्वमवत्युदितपौरुषः तमोमात्रामुपादाय प्रतिसंरुद्धविक्रमः कालेनानुगतः शेषास्ते तूष्णीन्दिनात्यये तमेवानुविलीयन्ते लोका भूरादयस्त्रयः निशायामनुवृत्तायान्निर्मुक्तशशिभास्करे त्रिलोक्यान् दह्यमानायां शक्त्या सङ्कर्षणाग्निना यान्त्यूष्मणा महर्लोकाज्जनमृभ्वादयोर्दिताः तावत्त्रिभुवनं सद्यः कल्पान्ते विषसिन्धवः प्लावयन्त्युत्कटाटोपचण्डवातेरितोर्मयः अन्तः स तस्मिन् सलिल आस्तेऽनन्तासनो हरिः योगनिद्रामीलिताक्षस्तूयमानो जनालयैः एवं विधैरहोरात्रैः कालगत्योपलक्षितैः अपेक्षितमिवास्यापि परमायुर्वयःशतम् यदर्धमायुषस्तस्य परार्धमभिधीयते पूर्वः परार्धोपक्रान्तो ह्यपरार्धोऽद्यवर्तते पूर्वस्यादौ परार्धस्य ब्राह्मो नाम महानभूत् कल्पो यत्राभवद्ब्रह्मा शब्दब्रह्मेति यं विदुः तस्यैव चान्ते कल्पो भूद्यं पाद्ममभिचक्षते यद्धरेर्नाभिसरस आसील्लोकसरोरुहम् अयं तु कथितः कल्पो द्वितीयस्याद्य भारत वाराह इति विख्यातो यत्रासीत् सूकरो हरिः कालोऽयं द्विपरार्धाख्यो निमेष उपचर्यते अव्याकृतस्यानन्तस्य ह्यनादेर्जगदात्मनः कालोऽयं परमाण्वादिर्द्विपरार्धान्त ईरितः नैवेष्टे यः प्रभुर्भूम्न ईश्वरो धाममानिनाम् विकारैः षोडशैर्युक्तो विशेषादिभिरावृतः आण्डकोशो बहिरयं 50,000,000,000 दशोत्तराधिकैर्यत्र प्रविष्टः परमाणुवत् लक्ष्यन्तेऽन्तर्गताश्चान्ये कोटिशो ह्यण्डराशयः यमाहुरक्षरं ब्रह्म सर्वकारणकारणम् विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः मैत्रेय उवाच इति ते वर्णितः क्षत्तः कालाख्यः परमात्मनः महिमा वेदगर्भोऽथ यदस्राक्षीन्निबोध मे ससर्जाग्रेन्धतामिश्रमथतामिश्रमादिकृत् महामोहञ्च मोहञ्च तमश्चाज्ञानवृत्तयः दृष्ट्वा पापीयसीं सृष्टिन्नात्मानं बह्वमन्यत भगवद्ध्यानपूतेन मनसान्यांस्ततोऽसृजत् सनकञ्च सनन्दञ्च सनातनमथात्मभूः
सनत्कुमारञ्च मुनिन्निष्क्रियानूर्ध्वरेतसः तान् बभाषे स्वभूः पुत्रान् प्रजासृजत पुत्रकाः तन्नैच्छन्मोक्षधर्माणो वासुदेवपरायणाः सोऽवज्ञातः सुतैरेवं प्रत्याख्यातानुशासनैः क्रोधं दुर्विषहं जातं नियन्तुमुपचक्रमे धिया निगृह्यमाणोऽपि भ्रुवोर्मध्यात् प्रजापतेः सद्यो जायत तन्मन्युः कुमारो नीललोहितः स वैरुरोददेवानां पूर्वजो भगवान् भवः नामानि कुरु मे धातस्थानानि च जगद्गुरो इति तस्य वचः पाद्मो भगवान् परिपालयन् अभ्यधाद्भद्रया वाचा मा रोदीस्तत्करोमि ते यदरोदीः सुरश्रेष्ठसोद्वेग इव बालकः ततस्त्वामभिधास्यन्ति नाम्ना रुद्र इति प्रजाः हृदिन्द्रियाण्यसुर्व्योमवायुरग्निर्जलं मही सूर्यश्चन्द्रस्तपश्चैव स्थानान्येकादशैव ते मन्युर्मनुर्महानासो महाञ्छिवरुतध्वजः मरुरेता भवः कालो वामदेवो धृतव्रतः धीर्वृत्तिरचलो माचनियुत्सर्पिरिलाम्बिका इरावती सुधा दीक्षा रुद्राण्यो रुद्रते स्त्रियः गृहाणैतानि नामानि स्थानानि च सपोषणम् आभिसृज प्रजा बह्वीः प्रजानामसि यत्पतिः इत्यादिष्टः स गुरुणा भगवान् नीललोहितः सत्त्वाकृतिस्वभावेन ससर्जात्मसमाः प्रजाः रुद्राणां रुद्रसृष्टानां समन्ताद्ग्रसतां जगत् निशाम्यासङ्ख्यशो यूथान् प्रजापतिरशङ्कत अलं प्रजाभिः सृष्टाभिरीदृशीभिः सुरोत्तमा त्वया सह दहन्तीभिर्दिशश्चक्षुर्भिरुल्बणैः तप आतिष्ठ भद्रन्ते सर्वभूतसुखावहम् तपसैव यथा पूर्वं स्रष्टा विश्वमिदं भवान् तपसैव परं ज्योतिर्भगवन्तमधोक्षजम् सर्वभूतगुहावासमञ्जसा विन्दते पुमान् मैत्रेय उवाच एवमात्मभुवादिष्टः परिक्रम्य गिरां पतिम् बाढमित्यमुमामन्त्रविवेश तपसे वनम् अथाभिध्यायतः सर्गं दशपुत्राः प्रजज्ञिरे भगवच्छक्तियुक्तस्य लोकसन्तानहेतवः मरीचिरत्र्यङ्गिरसौ पुलस्त्यः पुलहः क्रतुः भृगुर्वसिष्ठो दक्षश्च दशमस्तत्र नारदः उत्सङ्गान्नारदो जज्ञे दक्षोऽङ्गुष्ठात् स्वयंभुवः प्राणाद्वसिष्ठः सञ्जातो भृगुस्त्वचिकरात् क्रतुः पुलहो नाभितो जज्ञे पुलस्त्यः कर्णयो ऋषिः अङ्गिरा मुखतोक्ष्णोत्रिर्मरीचिर्मनसोऽभवत् धर्मस्तनाद्दक्षिणतो यत्र नारायणः स्वयम् अधर्मः पृष्ठतो यस्मान्मृत्युर्लोकभयङ्करः हृदि कामो भ्रुवोः क्रोधो लोभश्चाधरदच्छदात् आस्याद्वाक्सिन्धवो मेढ्रान्निरतिः पायोरघाश्रयः छायायाः कर्दमो जज्ञे देवहूत्याः पतिः प्रभुः मनसो देहतश्चेदं जज्ञे विश्वकृतो जगत् वाचं दुहितरं तन्वीं स्वयंभूर्हरतीं मनः अकामाञ्चकमेक्षत्तः सकाम इति न श्रुतम् तमधर्मे कृतमतिं विलोक्य पितरं सुताः मरीचिमुख्या मुनयो विस्रम्भात् प्रत्यषेधयन् नैतत्पूर्वैः कृतं त्वद्य न करिष्यन्ति ये परे यस्वान् दुहितरं गच्छेदनिगृह्याङ्गजं प्रभुः तेजीयसामपि ह्येतन्न सुश्लोक्यं जगद्गुरो यद्वृत्तमनुतिष्ठन् वै लोकः क्षेमाय कल्प्यते तस्मै नमो भगवते य इदं स्वेन रोचिषा आत्मस्थं व्यञ्जयामास स धर्मं पातुमर्हति
स इत्थं गृणतः पुत्रान् पुरो दृष्ट्वा प्रजापतीन् प्रजापतिपतिस्तन्वीन् तत्याजव्रीडितस्तदा तान् दिशो जगृहुर्घोरान्नीहारं यद्विदुस्तमः कदाचिध्यायतः स्रष्टुर्वेद आसंश्चतुर्मुखात् कथं स्रक्ष्याम्यहं लोकान् समवेतान् यथा पुरा चातुर्होत्रं कर्मतन्त्रमुपवेदनयैः सह धर्मस्य पादाश्चत्वारस्तथैवाश्रमवृत्तयः। विदुर उवाच स वै विश्वसृजामीशो वेदादीन् मुखतो सृजत् यद्यद्येनासृजद्देवस्तन्मे ब्रूहि तपोधन। मैत्रेय उवाच ऋग्यजुस्सामाथर्वाख्यान् वेदान् पूर्वादिभिर्मुखैः शस्त्रमिज्यां स्तुतिस्तोमं प्रायश्चित्तं व्यधात् क्रमात् आयुर्वेदं धनुर्वेदं गान्धर्वं वेदमात्मनः स्थापत्यं चासृजद्वेदं क्रमात् पूर्वादिभिर्मुखैः इतिहासपुराणं च पञ्चमं वेदमीश्वरः सर्वेभ्य एव वक्त्रेभ्यः ससृजे सर्वदर्शनः षोडशयुक्तौ पूर्ववक्त्रात् पुरीष्याग्निष्टुतावथ आप्तोर्यामातिरात्रौ च वाजपेयं स गोसवम् तपः शौचं दया सत्यं धर्मस्येति पदानि च आश्रमाश्च यथासङ्ख्यमसृजत् सह वृत्तिभिः सावित्रं प्राजापत्यं च ब्राह्मं चाथ बृहत्तथा वार्तासञ्चयशालीनं शिलोञ्छ इति वै गृहे वैखानसावालखिल्योदम्बराः फेनपावने न्यासे कुटीचकः पूर्वं बहूदो हंसनिष्क्रियौ आन्वीक्षिकीत्रयी वार्ता दण्डनीतिस्तथैव च एवं व्याहृतयश्चासन् प्रणवेनास्पदं गताः तस्योष्णिगासील्लोमभ्यो गायत्री च त्वचो विभोः त्रिष्टुप्मांसात् स्नुतोऽनुष्टुप्जगत्यस्नः प्रजापतेः मज्जायाः पङ्क्तिरुत्पन्ना बृहती प्राणतोऽभवत् स्पर्शास्तस्याभवन् जीवात् स्वरो देह उदाहृतः ऊष्माण इन्द्रियाण्याहुरन्तस्था बलमात्मनः स्वराः सप्तविहारेण भवन्ति स्म प्रजापतेः शब्दब्रह्मात्मनस्तातव्यक्ताव्यक्तात्मनः प्रभोः ब्रह्मानुभावविततो नानाशक्त्युपबृंहितः ततो परामुपादाय ससर्गाय मनो दधे ऋषीणां भूरिवीर्याणामपि सर्गमविस्तृतम् ज्ञात्वा तद्धृदये भूयश्चिन्तयामास कौरव अहो अद्भुतमेतं मे व्यापृतस्यापि नित्यदा न ह्येधन्ते प्रजानूनं दैवमत्र विघातकम् एवं युक्तिमतस्तस्य दैवं चावेक्षतस्तदा कस्य रूपमभूद्वेधा यत्कायमभिचक्षते ताभ्यां रूपविभागाभ्यां मिथुनं समपद्यत यस्तु तत्र पुमांसो भून्मनुस्वायम्भुवस्वराट् स्त्रीर्यासीच्छतरूपाख्या महिष्यस्य महात्मनः तदा मैथुनधर्मेण प्रजा एधां बभूविरे स चापि शतरूपायां पञ्चापत्यान्यजीजनत् प्रियव्रतोत्तानपादौ तिस्रः कन्याश्च भारत आकूतिर्देवहूतिश्च प्रसूतिरिति सत्तमा आकूतिं रुचये प्रादात् कर्दमायतु मध्यमाम् दक्षायादात् प्रसूतिं च यत आपूरितं जगत्